भेदः पूर्वं कदाचित् कश्चन राजा धर्मीना राज्यं परिपालयन् आसीत् आदर्शराजः इति तस्य कीर्तिः सर्वत्र प्रसृता आसीत् कदाचित् सह राजा मृगयार्थं अरण्यं गतवान् मृगायायां दीनः सह घोरारण्ये मार्गभ्रष्टः सन् पिपासया भुक्षया च कस्यचित् मुनीहि आश्रमं प्राप्तितवान् मुनि नेत्रेणी मेल्य राजा तं साष्टाङ्गं प्रणम्य महात्मन् मार्गभ्रष्टः सन् अहं पिपासया भोक्षया च पीड्यमानः अस्मिन् घोरारण्ये भ्रमन् अस्मि भवतः आश्रमे किञ्चित् कालम् यावत् विश्रान्तिसुखम् अनुभवितुम् अवकाशः किं प्राप्येत इति विनयेन पृष्टवान् तदा मुनिः नेत्रे निमील्य एव अवश्यं भवान् विश्रान्तिम् अत्र अनुभवितुम् अर्हति एतस्य देशस्य परिपालकः राजा धर्मात्मा अस्ति अतः पिपासा बुभुक्षयोः चिन्ता एव नास्ति एतस्मिन् देशे आश्रमे विद्यमानं यत्किञ्चित् फलम् पर्णम् वा भवान् खादति चेदपि तत् रुचिकरम् एव भवति अतः यस्य कस्यचित् वा फलस्य पर्णस्य वा खादनेन भवान् स्वस्य बुभुक्षाम् निवारयितुम् अर्हति इति उक्तवान् आश्चर्यचकितः राजा वृक्षे विद्यमानम् किञ्चित् फलम् अवचित्य मुखे स्थापितवान् तत्फलम् रुचिकरम् मधुरम् च आसीत् अतः राज्ञः बुभुक्षया पिपासा च निवारिता अभवत् मानसिकीम् शारीरिकीम् च शान्तिम् प्राप्तवान् सः किञ्चित् किञ्चित्कालम् यावत् विश्रान्तिम् अनुभूय आनन्देन राजधानीम् प्रत्यागतवान् राजा सः प्रासादम् गत्वा चिन्तितवान् यत् मम धर्मपालनस्य विषयः सर्वैः यथा ज्ञायते तथा करणीयम् इति अतः सः एकदा स्वाधीनान् राजानः उन्नताधिकारिणः पुरप्रमुखान् च भोजनार्थम् आहूतवान् भोजनार्थम् निम्बपर्णानाम् उपसेचनम् कारवेल्लस्य पायसम् च कुर्वन्तु इति पाचकान् आदिष्टवान् च केनापि विशिष्टेन उद्देशेन राज्ञा एवम् सूचितम् स्यात् इति मत्वा पाचकाः राज्ञः सूचनायाः अनुगुणम् एव पाकं सज्जीकृतवन्तः राजा अतिथिभिः सह भोजनार्थम् उपविष्टवान् किन्तु तस्य अवमानः एव अभवत् यतः तेन कारितः पाकः अत्यन्तं तिक्तः आसीत् अनुक्षणं भोजनं स्थगयित्वा पुनश्च पाकं कारयित्वा सर्वेषां कृते भोजनव्यवस्थां कारितवान् राजा एतेन राज्ञः मानः तु रक्षितः अभवत् किन्तु किमर्थम् एवम् अभवत् मुनेः आश्रमे किमर्थं फलानि मधुराणि आसन् अत्र किमर्थं तिक्तानि अभवन् इत्येतादृशानाम् प्रश्नानाम् उत्तरं तु न प्राप्तम् राज्ञा पाचकानाम् दोषः स्यात्त्वा సంశయ నింబపర్ణం కారవేళ్ల ఆస్వాదిత తదుభయమీ తిమే నాస్తి ఏచకానా దోష రాజా ప్రవృత్త కారణం జ్ఞాతుం ఇచ్చన్ రాజా అనుక్షణ ప్రస్థాయ ము ఆశ్రమం ప్రవృత్తం నివేద్య స్వామిన్ సర్వం సర్వచికరం ఆసీ किन्तु अद्य सर्वस्य अपि फलस्य स्वलक्षणानि एव दृष्टिगोचराणि जातानि सन्ति एतस्य रहस्यं रहस्य कृपया विवृणोतु इति उक्तवान् तदा मुनिः तदा भवान् एव राजा इति अजानन् अहम् भवतः धर्मशीलताम् श्लाघितवान् अतः भवती अहङ्कारः उत्पन्नः आत्मनः महिमानम् परीक्षितुम् इष्टवान् भवान् महिमानः स्वयम् प्रकाशन्ते परीक्षायाः स्पर्धयाः वा विषयाः न ते इति उक्तवान् तदा राजा क्षमाम् सम्प्रार्थ्य स्वराजधानीम् प्रत्यागतवान् अहङ्कारम् सर्वथा परित्यक्तवान् च समाप्तः